गणपतये नमः। ॐ विष्णवे नमः। स्तोत्र श्रृंखला में आज भगवान श्री महाविष्णु का श्री परमहंस स्वामी ब्रह्मानंद विरचित श्री हरि स्तोत्रम का पाठ करेंगे। श्री महाविष्णु को प्रसन्न करने के लिए वेदों और पुराणों में बहुत से मंत्रों और ऋचाओं का वर्णन है। यह सभी श्लोक के रूप में है और संस्कृत में लिखे हुए हैं। इन्हीं श्लोकों और मंत्रों के बीच में श्री हरि स्तोत्रम का भी एक विशेष दिव्य स्थान है। इस स्तोत्र में श्री विष्णु के आकार, प्रकार, उनके स्वरूप, उनके पालक गुण और रक्षात्मक रूप के बारे में वर्णन है। यह पूरी तरह भगवान श्री हरि विष्णु को समर्पित है। इस स्तोत्र की रचना श्री आचार्य ब्रह्मानंद द्वारा की गई है और इस हरि स्तोत्र के पाठ से भगवान विष्णु के साथ माँ लक्ष्मी का भी आशीर्वाद मिलता है, माँ लक्ष्मी की भी कृपा मिलती है। इस स्तोत्र को भगवान श्री हरि की उपासना के लिए शक्तिशाली स्तोत्र कहा गया है। श्री हरि स्तोत्र का पाठ करने से पहले कुछ बातों का विशेष ध्यान रखना चाहिए कि पाठ शुरू करने से पहले सुबह उठकर नित्य क्रिया के बाद श्री गणेश का पूजन करके फिर पूजा शुरू करें। पाठ को शुरू करने के बाद बीच में रुकना या उठ बैठना या अन्य कोई किसी से बात करना वर्ज्य है। एकाग्रचित्त होकर पूर्ण समर्पित होकर पाठ करने से ही पूर्ण फल मिलता है। श्री हरि स्तोत्र के जप से मनुष्य को तनाव से मुक्ति मिलती है। इसके साथ ही जप से भगवान विष्णु की विशेष कृपा मिलती है, जीवन में आगे बढ़ने की शक्ति मिलती है। और अगर आप किसी बुरी लत या व्यसन या गलत संगत में फंसे हैं तो इससे छुटकारा भी मिलता है। पूरी श्रद्धा भाव से यह पाठ करने से मनुष्य वैकुंठ लोक को भी प्राप्त हो सकता है। मनुष्य को दुख, शोक, जन्म मरण के बंधन से भी मनुष्य को मुक्ति मिलती है या वह मुक्त हो सकता है। इस तरह से ये श्री हरि स्तोत्रम आज हम इसका पाठ करेंगे। ॐ गं गणपतये नमः। श्री विष्णवे नमः। श्री हरि स्तोत्रम्। जगज्जालपालं कचत्कण्ठमालं शरच्चन्द्रबालं महादैत्यकालं नभो नीलकायं दुरावारमायं सुपद्मासहायं भजेऽहं भजेऽहम्। सदाम्बोधिवासं गलत्पुष्पहासं जगत्संनिवासं शतादित्यभासं गदाचक्रशस्त्रं लसत्पीतवस्त्रं हसच्चारुवक्रं भजेऽहं भजेऽहम्। रमाकण्ठहारं श्रुतिव्रातसारं जलान्तविहारं धराभारहारं चिदानन्दरूपं मनोज्ञस्वरूपं धृतानेकरूपं भजेऽहं भजेऽहम्। जराजन्महीनं परानन्दपीनं समाधानलीनं सदैवानवीनं जगज्जन्महेतुं सुरानीककेतुं त्रिलोकैकसेतुं भजेऽहं भजेऽहम्। कृताम्नायगानं खगाधीशयानं विमुक्तेर्निदानं हरारातिमानं स्वभक्तानुकूलं जगद्वृक्षमूलं निरस्तार्थशूलं भजेऽहं भजेऽहम्। समस्तामरेशं। द्विरेभाशकेशं जगद्बिम्बलेशं हृदाकाशदेशं सदा दिव्यदेहं विमुक्ताखिलेहं सुवैकुण्ठगेहं भजेऽहं भजेऽहम्। सुरालीबलिष्ठं त्रिलोकीवरिष्ठं गुरूणां गरिष्ठं स्वरूपैकनिष्ठं सदा युद्धधीरं महावीरवीरं भवाम्भोधितीरं भजेऽहं भजेऽहम्। रमावामभागं तलानग्ननागं कृतादीनयागं गतारागरागं मुनीन्द्रैः सुगीतं सुरैः सम्परीतं गुणौघैरतीतं भजेऽहं भजेऽहं गुणौघैरतीतं भजेऽहं भजेऽहं गुणौघैरतीतं भजेऽहं भजेऽहम्। इदं यस्तु नित्यं समाधाय चित्तं पठेदष्टकं कष्टहारं मुरारे स विष्णोर्विशोकं ध्रुवं याति लोकं जराजन्मशोकं पुनर्विन्दतेनो स विष्णोर्विशोकं ध्रुवं याति लोकं जराजन्मशोकं पुनर्विन्दतेनो पुनर्विन्दतेनो पुनर्विन्दतेनो। इति श्री परमहंस स्वामी ब्रह्मानंद विरचित श्री हरिस्तोत्रं सम्पूर्णं। श्री नारायणार्पणमस्तु। शुभं भवतु, शुभं भवतु, शुभं भवतु।